कृपया आरम्भं करोतु। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः महोदय। धन्यवादः महोदय। अद्य वयं रघुवंशस्य अन्तिमश्लोकद्वयम् अस्ति। तयोः अन्वयरचनां कुर्मः। परीक्षार्थं एतत् श्लोकद्वयम् अवशिष्यते। तदनन्तरम् अन्वयरचनां विषये किमपि अन्यं श्लोकं नास्ति। अस्तु, गतसप्ताहे वयं कियत्पर्यन्तं दृष्टवन्तः? किम् अभवत्? कोऽपि स्मरति वा? अम्, दिलीपस्य हा, सेवायाः हा, गौः अतीव सन्तुष्टा अभवत्। हा, आ, सा दिलीपं आम्, आम्, वरम् अददत्। हा, हा, आ, आ, हा, उत्तमम् उत्तमं, कृपया वदतु, उत्तममस्ति। हा, सा अग्रे वदति, अहं साक्षात् हा, कामधेनुः अस्मि। सा साक्षात् कामदुघा। हा, कामधेनुः अस्मि। आ, हा, केवलं अहं केवलं परीक्षम्। क्षीरमेव न दातुं शक्नोमि। अन्यत् यत्किमपि भवतः मनसि आकाङ्क्षा अस्ति तदपि अहं पूरयितुं शक्नोमि इति वदति। उत्तमम्। अस्तु, तदनन्तरं किं भवति इति अद्य वयं पश्यामः। नमस्ते महोदय। नमस्ते महोदय। दृश्यते वा? आं महोदय। हा, अस्तु, सुधा महोदय, भवती कृपया पठतु। सन्तानकामाय तथेति कामं राज्ञे प्रतिश्रुत्य पयस्विनी सा दुग्ध्वा पयः पत्रपुटे मदीयं पुत्रोपभुङ्क्ष्वेति तम तम तमादिदेशः। तम् अधिदेश, तमधिदेश। तम् अधिदेश आ, तमादिदेश। न आ- न आकार। तमधिदेश। If Mahodaya, you take Soumya Krishnapur's was Tamadi. There was a Dirgha Makara there. एवं वा? तम् अधिदेश, तम् तम् अत्र अधिदेश। अत्र पश्यन्तु, तम् प्लस्
अधिदेश। अधिदेश आकारः कुतः आगच्छति? दीर्घं कथम् आगच्छति? आम् महोदय। आदिदेश इति वा? अधिदेश आ, वा? श्लोक श्लोकस् श्लोक श्लोकायाम् आदिदेश अस्ति सौम्या कृष्णपुर्स् एक्स्प्लेनेशन् मध्ये और पीपीटी हैड आदिदेश पश्यामः। अस्तु, प्लस् दिश् आदिदेश। अस्तु, धन्यवादः। मम दोषः। हा, अधिदेश। हा, पुनः एकवारं सम्पूर्णं पठतु। सन्तानकामाय तथेति कामं राज्ञे प्रतिश्रुत्य पयस्विनी सा दुग्ध्वा पयः पत्रपुटे मदीयं पुत्रोपभुङ्क्ष्वेति तमादिदेश। आ, सन्तानकामाय तथेति कामं राज्ञे प्रतिश्रुत्य पयस्विनी सा दुग्ध्वा पयः पत्रपुटे मदीयं पुत्रोपभुङ्क्ष्वेति तमादिदेश। प्रथमं नन्दिनी वदति किमपि वरं इच्छति चेत् पृच्छतु इति। तदनन्तरं किं भवति? दिलीपः पृच्छति। दिलीपस्य आकाङ्क्षा का अस्ति? सः किं पृच्छति? प्रजा प्रजार्थं व्रतं धारयतः सन्तानम् इच्छति सन्तानं। सः। अतः एव सः नन्दिन्याः सेवां करोति। आ, अतः सः नन्दिनीं पृच्छति, अहं सन्तानम् इच्छामि, कृपया सन्तानं ददातु इति पृच्छति। तदनन्तरं नन्दिनी नन्दिनी तथा तथा इति तथास्तु इति वदति। तथास्तु इति वदति। कीदृशी नन्दिनी? पयस्विनी नन्दिनी। पयस्विनी इत्युक्ते पयः। पयः इत्युक्ते दुग्धं। दुग्धं। तपस्विनी इत्युक्ते तेजस्विनी, तपस्विनी। हा, पयः अस्य अस्ति। अस्याः अस्ति। अस्य सत्यं। यस्य अन्तर्भागे पयः अस्ति, तादृशी नन्दिनी तथास्तु इति वदति। इत्युक्ते भवतः सन्तानं भवेत् इति वरं ददाति। राज्ञे दिलीपाय वरं ददाति। तदनन्तरं किं वदति? आदेशं ददाति। तम् आदिदेश आदेशं ददाति। कीदृशम् आदेशं ददाति? पत्रपुटे मदीयं पयः दुग्ध्वा उपभुङ्क्ष्व इति आदेशं ददाति। पत्रपुटे इत्युक्ते पर्ण पर्णपात्र। पर्णपात्र। सत्यं। पर्णपात्रे मदीयं पयः। मदीयं पयः इत्युक्ते नन्दिन्याः स्वयं दुग्धं। दुग्धं दुग्ध्वा। दुग्ध्वा इत्युक्ते having milked। सत्यं। दुग्ध्वा पत्रपुटे दुग्ध्वा
उपभुङ्क्ष्व उपभुङ्क्ष्व गेस् कर्तुं शक्नुमः तस्य अर्थः कः इति। सेविङ्ग् स्टफ् स्वी स्वीकरोतु स्वीकरोतु आहार आ पिबतु इत्यादि आदेशं ददाति एवं सामान्य अर्थः। अवगतं वा सर्वैः सामान्य अर्थः कः इति? पठतु कृपया। सन्तानम् इच्छते दिलीपाय नन्दिनी तथास्तु इति वरं दत्तवती मम क्षीरं पिब इत्यपि आज्ञापितवती आज्ञापितवती। अस्तु पदविच्छेदं करोतु कृपया। सन्तानकामाय हम्म, तथा इति हम्म, कामं हम्म, राज्ञे हम्म, प्रतिश्रुत्य हम्म। महोदय एकनिमिषम्। हा, पयस्विनी सा हम्म, दुग्ध्वा पयः पत्रपुटे मदीयं पुत्रोप हा, पुत्र उप हा, पुत्र उपभुङ्क्ष्व हा, इति तम् आदिदेश उत्तमं। सन्तानकामाय तथा इति कामं राज्ञे प्रतिश्रुत्य पयस्विनी सा दुग्ध्वा पयः पत्रपुटे मदीयं पुत्र उपभुङ्क्ष्व इति तम् आदिदेश। अत्र टङ्कणदोषः अस्ति, अहं शुद्धिं करोमि अनन्तरं। हा, सन्धिविच्छेदं करोतु। तथा इति प्लस् इ गुणसन्धि तथा इति हा, कामं अनुस्वार हा, अनुस्वारसन्धि राज्ञे प्रतिश्रुत्य पैस्मि सा दुग्ध्वा पयः पत्रपुटे मदीयं महोदय मदीयं हा, डु वि मम इयं तद्धितप्रत्यय सत्यं। तदितप्रत्यय हम्म। शुड् बि मदीयमेव मदीयमेव। मदीयम् मदीयं हा, पुत्र हम्म, उपभुङ्क्ष्व हम्म, पुत्र गुणसन्धि पुत्र उपभुङ्क्ष्व हम्म, भुङ्क्ष्व इति हम्म, प्लस् इ अगेन् गुणसन्धि हम्म, तम् आदिदेश हम्म, तमादिदेश देस् नो सन्धि उत्तमम्। तथा इति गुणसन्धि पुत्र उपभुङ्क्ष्व पुत्रोपभुङ्क्ष्व अत्रापि गुणसन्धि उपभुङ्क्ष्व इति उपभुङ्क्ष्वेति कुत्रापि गुणसन्धि अत्र कामं राज्ञे मदीयं पुत्र अत्र अनुस्वारसन्धिः अस्ति। तदनन्तरं सन्तानकामाय सन्तान इस् इट् वन् वर्ड् महोदय एकमेव सन्तानकामाय पदं एकमेव सन्तानकाम इति पदम्। सन्तानकाम अकारान्त पुल्लिङ्ग सन्तानकाम पदं चतुर्थी विभक्ति एकवचनं सन्तानकामाय अर्थः कः? म्, म्, अ, सन्तानम् इच्छति यः सन्तानम् यः इच्छति इच्छति तस्मै चतुर्थी विभक्ति अस्ति किल? आम् सन्तानम् इच्छते इच्छति अथवा इच्छत् इति शत्रुप्रत्यय इच्छते। पुत्रकामाय पुत्रकामेष्टि यागम् इत्यपि कुर्वन्ति किल केचन राज्ञः। अग्रे तथा अव्ययम् हम्म, इति अव्ययम्
हम्म। कामं कामम् इस् इच्छा। पदविवरणं किम्? ओ अकारान्त इस् इट् पुल्लिङ्ग नपुंसकलिङ्ग आ, न जानामि। चिन्ता नास्ति, अग्रे वदतु। राज्ञे न न, विभक्ति वचनम् इत्यादि। विभक्ति द्वितीया विभक्ति एकवचनं। सत्यम्। अत्र पुल्लिङ्गम् अस्ति कामशब्दस्य द्वितीय एकवचनरूपम्। इच्छा इति साधारणतया कामशब्दस्य अर्थः अस्ति। अस्मिन् सन्दर्भे वरम् इत्यपि वर वर इत्यपि अर्थः अस्ति कामशब्दस्य। अस्मिन् सन्दर्भे वरम् इति उचितं भवति। आम्, आम्, कामं आ, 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 प्रतिश्रुत्य, अग्रे प्रतिश्रुत्य पश्यामः। तस्मिन् समये अहं वक्ष्यामि। राज्ञे। राज्ञे अ, नकारान्त राजन् शब्दः चतुर्थी विभक्ति एकवचनं आ, राज्ञे। आ, अर्थः अम्, भूपालः भूपालाय भूपालाय, नृपाय, भूपाल दिलीपाय। सन्तानकामाय राज्ञे। अत्र सन्तानकामाय इति किमस्ति राज्ञे पदस्य? विशेषणं। विशेषणम् अस्ति। प्रतिश्रुत्य। प्रतिश्रुत्य इस् लबन्तम् हा, अव्ययं प्रति अनुस्वार नो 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 नाट् अनुस्वार उपसर्ग उपसर्ग। उपसर्ग एण्ड् श्रु लबन्तमस्ति सो इट्स् अव्ययम्। अव्ययम्। अर्थं जानाति वा? नैव नो महोदय। कोऽपि जानाति वा प्रतिश्रुत्य इत्यस्य अर्थः कः इति? अस्ति। Promise इति आङ्ग्लभाषायां नाम संस्कृते सत्यं प्रयत्नं करोति। प्रति सत् वदतु। प्रतिश्रुत्य वदतु मधुमती महोदय, किं वदति? um, अस्तु। प्रतिज्ञाय इति अर्थः अस्ति। प्रतिज्ञां दत्वा इति चिन्तयतु। वरं प्रतिज्ञाय, अ, कामं सन्तानकामाय राज्ञे अ, कामं प्रतिश्रुत्य वरं दत्वा इति अस्ति। अवगतम्? वरं दत्वा। पयस्विनी हम्म, ईकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनं हम्म, सा पयस्विनी। हम्म। अर्थः कः? हम्म, दुग्धयुक्तं गौः नन्दिनी। युक्ता। हा, हाँ, युक्ता। हाँ। गोः, गौन। ओ, गो, गो ओकारांत शब्द। गौः आं गाव, महोदय। गावः। प्रथमा विभक्ति एकवचनं गौः एव अस्ति महोदय। हाँ, कोशे गौः गावौ गावः। सत्यम्। आ, कोशे एवं दीयते दुग्धफेनी क्षीरविदारी। क्षीरविदारी इत्युक्ते क्षीरं ददाति, या क्षीरं ददाति, धेनुः नन्दिनी अथवा। सा दकारान्त तद् शब्द प्रथमा विभक्ति एकवचनं सा तत्र नन्दिन्याः विषये न अस्ति। आ, नन्दिनी। आ, दुग्ध्वा त्वा दुः हम्म, त्वा
and it is avyayam. Ah, Tuktva, meaning ah, the दोहनं कृत्वा doha. कोशे एवमस्ति दोहनं कृत्वा क्षीरं आ, आ, क्षीरं प्राप्य नन्दिन् नन्दिन्याः क्षीरं प्राप्य एवं पयः Payaha is payas. आ, Sakaranta Napunsakalingha Duktva Payaha Patrapute. Payanvi. So it is Dvitiya Vibhakti Ekavachanam. कथं द्वितीया इति वदति भवती Uh, because I was thinking in Telugu. So I got it in the Dvitiya. आ, Palani Patrapute. Palani Patrapute. That आ, way I took it. सत्यं पयः उपभुङ्क्ष्व इति अस्ति पयः I took. पयः पिब पयः आहार अथवा अतः द्वितीया विभक्तिः अस्ति पयः पयस् शब्दस्य प्रथमा द्वितीया विभक्तिरूपाणि कानि Yes. Mano, Manaha, Manasi, Manamsi. हम्म Payaha, Payasi, Payamsi. So, Dvitiya api Payaha, Payasi, Payamsi. सत्यम् अग्रे Kshiram. Patra Pute, Akaranta, Patra Puta, Shabda, Saptami. Saptami Vibhakti, Ekavachanam. Patra is Parnam. Parna पात्रे vessel. पात्रे Patre. पर्णपात्रे Parna Patre. And पर्णनिमित्ते पात्रे द्रोणे द्रोणः इत्यपि अस्ति हम्म, then Madiyam is Taddita. हा, Taddita कीदृशः Shabda. तद्धितः Uh, it is Iya Pratyaya Yukta Taddita Shabda. ईय कुत्र आगच्छति कस्मिन् तद्धितप्रत्ययः आगच्छति Mama, that is Matvar. Shashti. मध्वर्थीयः हम्म, मध्वर्थीय तद्धिते ईय एकं प्रभेदमस्ति किल मम विग्रहं किं तस्य Mama Iyam. मम इयं Mama Iyam. अत्र Madiyam. अत्र पयः इत्यस्य विषये अस्ति अतः इयं न इदं पयः Idam. नपुंसकलिङ्गमस्ति मम Angu. इदं पयः Idam. उपभुङ्क्ष्व अकारान्त नपुंसकलिङ्ग मदीयशब्दस्य द्वितीया एकवचनरूपं मम इति अर्थः पुत्रा अकारांत पुल्लिंग संबोधना प्रथमा विभक्ति पुत्रा can be वत्स पुत्रा न पुत्र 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 वत्स अग्रे उपभुङ्क्ष्व it is भुङ् भुज is it भुज उपा भुज लोट लकार मध्यम पुरुष एकवचन and अर्थः कः उपभुङ्क्ष्व स्वीकुरु और पिब आहार पिबा पिबा आत्मनेपदम् अस्ति आत्मनेपदम् कर्तरिप्रयोगः आत्मनेपदम् इति अव्ययं तं तं दकारान्त
तं दकारान्त द्वितीया विभक्ति एकवचनं तं कस्मिन् विषय कस्य विषय तं तं दिलीपं दिलीपम् आदिदेश आदि आदिदेश आदिदेश आ प्लस दिश दिदेश, so it is lit lakara. प्रथमा विभक्ति एकवचनं महोदय आदिदेश she has न न एकक्षणम् एतत् क्रियापदमस्ति वा no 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 क्रियापदं विभक्तिवचनं no कुतः no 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 आगच्छति प्रथमपुरुष लोट् लकार प्रथमपुरुष एकवचनं अर्थः कः आज्ञापितवती सत्यम् आज्ञापितवती सत्यम् प्रश्नः अस्ति वा अत्र धन्यवादः महोदय रोहिणी महोदय भवती अग्रे कर्तुम् इच्छति वा रोहिणी महोदय अस्ति वा अस्तु मधुमती महोदय भवती कर्तुम् इच्छति वा न महोदय न वा किमर्थम् इट्स् अ डिफिकल्ट् श्लोक महोदय अग्रिमश्लोकं कर्तुम् इच्छति वा अग्रिमश्लोक डिफिकल्ट् एतत् श्लोकं प्रयत्नं करोतु एतत् श्लोकं या ऐ केन् ट्रै दिस् करोतु सन्तानकामाय नाट् शूर् महोदय अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा अहम् इच्छामि महोदय रुक्मिणी महोदय वदतु सन्तानस्य कामः सन्तानकामः षष्ठी तत्पुरुष सन्तानकामः यस्य सः बहुव्रीहि तस्मै चतुर्थ्यर्थ बहुव्रीहि तस्मै सन्तानस्य कामः तस्मै एवं न कर्तुं शक्नुमः वा That's what I did. Santanasya kama तस्मै षष्ठी तत्पुरुष सन्तानस्य कामः षष्ठी तत्पुरुष सन्तानस्य कामः यस्य सः बहुव्रीहि तस्मै. That's what I said. न न किमर्थं तत्पुरुषः बहुव्रीहि एकस्य पदस्य एव भवति You first said सन्तानस्य कामः सन्तानकामः सन्तानस्य कामः तस्मै तावदेव किल यदि तत्पुरुषः अस्ति चेत् yes अस्तु चिन्ता नास्ति महोदय this can also be upapada samasa संतानं कामयते कामयते सत्यं महोदय since it is विशेषणमस्ति राज्ञे विशेषणमस्ति can't it be बहुव्रीहि कामः अत्र कामः इत्युक्ते किम् सन्तानकामः इत्युक्ते यः सन्तानम् इच्छति कस्य विषये कामः इति उपयुज्यते अत्र सन्तानविषये दिलीपस्य विषये so who is desiring who has that desire Dileepa so this kamaha
doesn't it refer directly to Dilipa? Mahodaya. Ah. That's why I feel it can be Bahuvrihi. न न बहुव्रीहि कदा उपयुज्यते यदा पूर्वपदम् उत्तरपदम् अन्यस्य विषये यदि अन्यं विषयं सूचयति आम, तस्मिन् समये बहुव्रीहिः भवति किल Okay. Okay. Got it, Mahodaya. हा अस्माकम् उदाहरणमस्ति किल विष्णोः पीताम्बरः पीताम्बरः हा हा Pitambaram तत् Vishnu. Mahodaya. पीताम्बरः तत्र पीतस्य विषये न वदामः अम्बरस्य विषये न परन्तु अत्र कामः साक्षात् दिलीपः कामः Mahodaya. वन् हू डिसैर्स् पत्रपुटे मधुमति महोदय I'm sorry. um, पत्रस्य पुटे प्रथमं कथं किं कर्तव्यं प्रथमविभक्त्यां कर्तव्यम् पत्रस्य अस् 1 minute महोदय पत्र पुटे व्हाट विभक्ति इज पुटे सेवेंथ सप्तमी विभक्ति सप्तमी विभक्ति प्रथमा विभक्ति रूपं किं तस्य पुटः सो पत्रस्य पत्रस्य पुटः पुटः अस्मिन् तस्मिन् पत्रस्य पुटः तस्मिन् षष्ठी तत्पुरुष अथवा पत्रनिर्मितः पुटः इत्यपि सौम्या महोदयया दीयते मध्यमलोपः तत्र निर्मित इति समस्तपदे न दृश्यते लोपः भवति तस्य अतः मध्यमलोपः धन्यवादः इदानीं प्रश्नान् पृच्छति वा महोदय सो पत्रनिर्मित इति पदम् अपि समस्तपदमेव सो पत्रेण निर्मितः सो सत्यं सत्यं मधुमती महोदय प्रश्नान् पृच्छति वा अत्र न महोदय रुक्मिणी महोदय भवती कर्तुम् इच्छति वा अहं प्रयत्नं करोमि महोदय प्रयत्नं करोतु अत्र क्रियापदद्वयमस्ति आदिदेश उपभुङ्क्ष्व आदिदेश क्षम्यताम् ओके कः आदिदेश आदिदेश का आदिदेश पयस्विनी सा आदिदेश कीदृशी सा पयस्विनी सा कम् आदिदेश तम् आदिदेश किं वक्त्वा किं कृत्वा आदिदेश प्रतिश्रुत्य आदिदेश किं कृत्वा
किम् उक्त्वा भवती उक्तवती अहं वदामि किं ओके कृत्वा ओ या किम् उक्त्वा प्रतिश्रुत्य आदिदेश कं किं प्रतिश्रुत्य उपभुङ्क्ष्व न न प्रतिश्रुत्य इत्युक्ते दत्त्वा किं दत्त्वा वरं दत्त्वा कामं दत्त्वा कामं दत्त्वा कामं दत्त्वा कामं दत्त्वा की एतत् प्रयत्न एतत् सन्तानकामाय राज्ञे अग्ने ओके कस्मै कामं प्रतिश्रुत्य आगच्छति किल या कस्मै राज्ञे कामं प्रतिश्रुत्य कीदृश कीदृशाय नो कीदृशाय राज्ञे सन्तानकामाय राज्ञे and then तथा तथा it's another iti also अत्र क्षम्यताम् अत्र तथा टेक् इट् अस् तथास्तु okay संशयः अस्ति कथं कथम् कथम् अग्रे अहं क्लू ददामि वरं दत्त्वा राज्ञे वरं दत्त्वा किम् इति वरं दत्त्वा किमिति किं किम् इति वरं दत्त्वा तथा इति वरं दत्त्वा किमिति प्रतिश्रुत्य किमिति किम् इति कामं प्रतिश्रुत्य तथा इति कामं प्रतिश्रुत्य उत्तमम् पुत्र उपभुङ्क्ष्व that is and then किम् उक्त्वा we already said that right no kim so there are two sentences here that Nandini speaks. One is tathastu and then the other one is he putra upabhukshva so kim uktva is appropriate अत्र उक्त्वा इति श्लोके नास्ति किं कृत्वा ओके किं कृत्वा उपभुङ्क्ष्व इति I see what you are trying to do किम् इति आदिदेश so okay then we can go किम् इति आदिदेश उपभुङ्क्ष्व इति आदिदेश वयं क्षम्यतां पुत्र उपभुङ्क्ष्व इति आदिदेश वयं साधारणतया सम्बोधनापदं तस्य प्रश्नं प्रष्टुं न शक्नुमः अस्मिन् सन्दर्भे समाधाने दातुं शक्नुमः पुत्र उपभुङ्क्ष्व हे वत्स पिब इति आदिदेश किम् उपभुङ्क्ष्व पयः उपभुङ्क्ष्व पयः उपभुङ्क्ष्व कस्मिन् पयः पत्रपुटे नो कस्याः पयः मदीयं पयः कस्मिन् उपभुङ्क्ष्व पत्रपुटे उपभुङ्क्ष्व इति न दुग्ध्वा इत्यपि अस्ति किं कृत्वा उपभुङ्क्ष्व दुग्ध्वा उपभुङ्क्ष्व आफ्टर् मिल्किङ्ग् मी ड्रिङ्क् मै मिल्क् पुत्र दुग्ध्वा पत्रपुटे
दुग्ध ओके उत्तमम्। अस्तु अवगतम्? उत्तमम्। किञ्चित् कठिनमस्ति अत्र वाक्यद्वयं नन्दिनी वदति कस्मै प्रतिश्रुत्य क्षम्यताम् का आदिदेश सा आदिदेश कीदृशी सा पयस्विनी सा कम् आदिदेश तम् आदिदेश किं कृत्वा आदिदेश प्रतिश्रुत्य किं प्रतिश्रुत्य कामं प्रतिश्रुत्य वरं दत्त्वा किम् इति प्रतिश्रुत्य तथास्तु इति प्रतिश्रुत्य कस्मै प्रतिश्रुत्य राज्ञे कीदृशाय राज्ञे सन्तानकामाय किम् इति आदिदेश पुत्र उपभुङ्क्ष्व इति किम् उपभुङ्क्ष्व मदीयं पयः किं कृत्वा उपभुङ्क्ष्व दुग्ध्वा कुत्र दुग्ध्वा पत्रपुटे दुग्ध्वा सुलभमेव किल? भवतः विवरणात् परः सुलभः अस्तु प्रश्नः अस्ति वा अत्र सन्देहः अस्ति वा सर्वैः अवगतं वा आकाङ्क्षाक्रमः? इदानीम् अन्वयं करोतु कृपया। किं द्रष्टुम् इच्छति? श्लोकं द्रष्टुम् इच्छति वा? श्लोकं नास्तु दट् इस् देर् दट्स् ओके सा पयस्विनी तं कामं तं सन्तानकामाय नो तम् अत्र नागच्छति। सन्तानकामाय राज्ञे नो सन्तानकामाय तथा इति प्रतिश्रुत्य पुत्र मदीयं पुत्र दुग्ध्वा मदीयं पयः दुग्ध्वा मदीयं पयः दुग्ध्वा मदीयं पयः पत्रपुटे दुग्ध्वा उपभुङ्क्ष्व इति तम् आदिदेश। उत्तमम् उत्तमम्। सन्तानकामाय राज्ञे तथा इति कामं प्रतिश्रुत्य पयस्विनी सा पुत्र मदीयं पयः पत्रपुटे दुग्ध्वा उपभुङ्क्ष्व इति तम् आदिदेश। उत्तमम्। प्रश्नः अस्ति वा अत्र? सन्देहः अस्ति वा? सर्वैः अवगतं वा? अग्रे सराम वदतु वदतु। I said महोदय। अस्तु अत्र तद्धितद्वयमस्ति। पयस्विनी तस्य विग्रहवाक्यं किम्? पयः अस्याः पयः अस्याः अस्ति इति पयस्विनी कीदृशः इनि प्रत्यय I don't know मत्वर्थीय तत्र विनि तस्मिन् विनि पयस् प्लस् विनि। उत्तमं। मदीयं मदीयं मम मम इयं नो पयः इत्यस्य विषये मदीयमस्ति। मदीयं पयः उपभुङ्क्ष्व। ओके मम
पयः नपुंसकलिङ्गं पदमस्ति। इदम् मम इदं Mhm. सम्बन्धार्थक तद्धितः। Tadgita. So that is a cha pratyaya. Okay. अस्मत् प्लस् छ प्रत्यय सत्यम्। So okay. अस्तु अन्तिमं श्लोकं कुर्मः। किञ्चित् कठिनमस्ति, परन्तु प्रयत्नं कुर्मः। राजश्री महोदय कृपया पठतु। प्रशान्त् महोदय प्रश्नः अस्ति वा? न महोदय। नमस्ते महोदय। नमस्ते। स नन्दिनी स्तन्यमनिन्दितात्मा। स नन्दिनी स्तन्यमनिन्दितात्मा। नन्दिनी स्तन्यम् अनिन्दितात्मा। सद्वत्सलो वत्सहुतावशेषं पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशोमूर्तमिवातितृष्णः। उत्तमम्। एतत् पदं पुनः पठतु कृपया। यशोमूर्तम् इव अतितृष्णः। एतत् पदं कृताभ्य अनुज्ञः वा कृताभ्यनुज्ञः कृता अभ्यनुज्ञः कृताभ्यनुज्ञः। एतत् पदं नन्दिनी स्तन्यम् अनिन्दितात्मा। उत्तमं। सम्पूर्णं पठतु। स नन्दिनी स्तन्यमनिन्दितात्मा सद्वत्सलो वत्सहुतावशेषं पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशोमूर्तमिवादितृष्णः। उत्तमं। स नन्दिनी स्तन्यम् अनिन्दितात्मा सद्वत्सलो वत्सहुतावशेषं पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशोमूर्तमिवातितृष्णः। अत्र किं भवति? पूर्वस्मिन् श्लोके किं दृष्टवन्तः? नन्दिनी वदति मम दुग्धं पिबतु इति। अस्मिन् श्लोके दिलीपः दुग्धं क्षीरं पिबति। तस्य विवरणम् अस्ति अत्र। नन्दिनी स्तन्यम् इत्युक्ते स्तनभागं। स्तनात् यत् आगच्छति तत् स्तन्यम्। पयः एव। नन्दिनी स्तन्यम्, नन्दिन्याः स्तनभागात् आगतः पयः पपौ इति क्रियापदमस्ति। पीतवान् अपिबत् इति अस्ति। सो द मोस्ट बेसिक वाक्य इज सः नन्दिन्याः स्तनभागात् अगच्छत् क्षीरं पपौ पीतवान्। अनिन्दितात्मा इत्युक्ते निन्दित अनिन्दित। सत्यम्। अनिन्दितात्मा कस्य विषये अस्ति? दिलीप। अतः अनिन्दितात्मा सः नन्दिनी स्तन्यं पपौ। सद्वत्सलः वत्सलः इत्युक्ते वत्सल यः वदतु न जानामि। वात्सल्येन यः वात्सल्यं प्रदर्शयति, यः प्रेमं प्रदर्शयति, स्नेहं प्रदर्शयति, सः वत्सलः. So normally we use it with vatsa, children, vatsalah.
सो सद् वत्सलः अत्र समासः अस्ति सत् टुवर्ड्स् गुड पीपल यः वात्सल्यं प्रदर्शयति पुनः एतत् विशेषणमस्ति दिलीपस्य विषये सद्वत्सलः सज्जनानां कृते यः वात्सल्यं प्रदर्शयति सः दिलीपः नन्दिनीस्तन्यं पपौ वत्स उत अवशेषम् अग्रे पुत पुत इत्युक्ते कुत इत्युक्ते आहुति यज्ञे यत्किमपि दास्यामः अग्निं दास्यामः हुत सत्यम् अवशेषम् अवशिष्टम् अवशिष्टं वत्स वत्स एतावत् पर्यन्तं वत्स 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 इति एकस्य विषये एव कालिदासः उक्तवान् कः नन्दिन्याः वत्स पुत्रः सत्यं किञ्चित् कठिनं पदम् अस्ति एतत् प्रथमं यदि धेनुः दुग्धं ददाति प्रथमं कुत्र गच्छति वत्से प्रति वत्साय गच्छति प्रथमं वत्सः पिबति तदनन्तरं हुताय उपयुज्यते प्रथमं वत्सः पिबति यत्किमपि तदनन्तरं स्तन्यभागे अस्ति तत् हुते उपयुज्यते तदनन्तरं यत्किमपि अवशिष्टमस्ति तत् क्षीरं दिलीपः पपौ अवगतम् अस्तु वशिष्ठेन तदनन्तरं कृताभ्यनुज्ञः अनुज्ञः अनुज्ञा इत्युक्ते न जानामि अनुज्ञा कोऽपि जानाति वा अज्ञः इत्युक्ते न अनुज्ञा न जानामि permission. आङ्ग्लभाषा संस्कृते अनुमति अनुमति उत्तमं कीदृशः दिलीपः पपौ कृता अनुज्ञा सो वसिष्ठेन कृता अनुज्ञा इत्युक्ते वसिष्ठः अनुमतिं दत्तवान् उत्तमं वसिष्ठः तं दिलीपम् अनुमतिं दत्तवान् सो कृताभ्यनुज्ञः अभि इति उपसर्गः एव अस्ति कृता अभ्यनुज्ञा यस्य सः so he who has received permission from Vasishta that type of Dilipa papau avagatam महोदय सो अनुमतिम् अनुज्ञः इति शब्दे किञ्चित् कृपा दया अपि अस्ति सत्यम् अनुमति परमिशन एव केवलं परमिशन अनुज्ञः इस् अनुमति इत्यस्मिन् पदे अपि कृपा अस्ति किल अहं यदि चिन्तयतु झटिति उदाहरणं अहं कार्यालये अस्मि मम किञ्चित् आरोग्यं सम्यक् नास्ति अहं मम अग्रजं पृच्छामि मम आरोग्यं सम्यक् नास्ति कृपया गृहं गन्तुम् अनुमतिं ददातु तस्मिन् समये सः अपि किञ्चित् दयापूर्वकरूपेण एव प्रदर्शति दयां प्रदर्शयति किल सम्बन्ध पर्यायपदम् अस्ति
शुभ्रं कृत कृत अपि अभ्यज्ञा इत्युक्ते कृत अभि अभि अनुज्ञा अभि अनुज्ञा कृता अभ्यनुज्ञा अनुज्ञा इति आकारान्त स्त्रीलिङ्गपदमस्ति सो कृता अभ्यनुज्ञा he who was given permission अनुज्ञा he who was given अनुज्ञा so abhi is upasarga forget abhi for a second कृता अनुज्ञा so कृता अनुज्ञा यस्य सः अस्तु अवगतम् अस्तु अस्तु शुभ्रं यशोमूर्तमिव अतितृष्णः अतितृष्णः तृष्णः इत्युक्ते कृष्णः इत्युक्ते Yes. सत्यं संस्कृते प्रशान्त महोदय संस्कृते पिपासा पिपासः अतिपिपासः अतितृष्णः अस्ति अत्र अतितृष्णः सः पपौ अत्र अतितृष्णः अतिपिपासितः केवलं लिटरल् सेन्स् एव अस्ति वा किमपि अन्यं निगूढम् अर्थम् अस्ति वा अन्य अर्थः अस्ति कः अस्ति अतितृष्णः इत्युक्ते पुत्राय अतितृष्णः क्षीरं पातुम् अतितृष्णः सः न तस्य सन्तानकामम् अस्ति तस्मिन् विषये अतितृष्णः अस्ति तादृशः दिलीपः नन्दिनी स्तन्यं पपौ चातुर्यं वाक्चातुर्यं महोदय सो ब्यूटिफुल सत्यं सामान्य अर्थः सर्वैः अवगतं वा आमां कृपया पठतु एकवारं सामान्यार्थः दिलीपः गुरोः अनुमतिं प्राप्य वत्स होम अवशिष्टं नन्दिन्याः क्षीरं पीतवान् पदविच्छेदं करोतु सः नन्दिनी स्तन्यम् अनिन्दितात्मा सद्वत्सलः वत्सहुतावशेषं पपौ वसिष्ठेन कृता अभ्यनुज्ञः शुभ्रं यशोमूर्तम् इव अतितृष्णः यशोमूर्तं तत्र छेदं यशः मूर्तम् इव अतितृष्णः अत्र विच्छेदं कर्तुं शक्नुमः वा वत्स उत अवशेषम् वत्स उत अवशेषम् उत्तमम् अत्रापि सद्वत्सलो अत्रापि कर्तुं शक्नुमः किल सत्वत्सलः सत्वत्सलः सः नन्दिनी स्तन्यम् अनिन्दित आत्मा सत्वत्सलः वत्स उत अवशेषं पपौ वसिष्ठेन कृत अभ्यनुज्ञः शुभ्रं यशः मूर्तम् इव अतितृष्णः सन्धिकार्यमपि करोतु महोदय कृता अभ्यनुज्ञः इति न भवति कृता कृता अभ्यनुज्ञा यस्य सः अत्र कृत अभ्यनुज्ञः इत्येव भवति वा अहं चिन्तयामि कृता अभ्यनुज्ञः महोदय यूजुअली in Samastapadam, the Purvapadam, though it is Strilinga, it is always Pullingavat. So Kruta becomes Kruta. कथम् एवम् अस्ति वा नियमः आम महोदय अहं विस्मृतवान् भवान् एव उक्तवान् महोदय अहं बाल्यकाले प्रायः उक्तवान् इदानीं
न न इदानीं भवान् समीचीनं पाठयति आम् महोदय। न न इदानीं स्मरामि सत्यं पुल्लिङ्गवत् भवति सत्यं धन्यवादः सन्धिकार्यं करोतु सन्धि सः विसर्गलोपः नन्दिनी स्तन्यम् अनिन्दितात्मा तत्र नास्ति सत्वत्सलः जस्त्वसन्धि वत्सलो वत्सलो वत्स तत्र विसर्गस्य गुणं गुण उत्तम गुणम् उत्तम गुण हुत अवशेषं तत्र दीर्घसन्धि हुतावशेषं पपौ वसिष्ठेन कृत अभ्यनुज्ञः दीर्घसन्धि शुभ्रम् अनुस्वारसन्धि यशो उत्तम गुणसन्धि यशो मूर्तम् इव अतितृष्ण अत्र किमस्ति गुणसन्धि वा न उत्तम गुणं यशो मूर्तम् उत्तम गुण मूर्तम् इव अतितृष्णः दीर्घसन्धि इव अतितृष्णः मूर्तम् इवातितृष्णः तत्र दीर्घसन्धि इव अतितृष्ण अत्र सवर्णदीर्घसन्धि सत्यम् उत्तमम् सः नन्दिनी स्तन्यं विसर्गस्य लोपः अनिन्दितात्मा हुतावशेषं कृताभ्यनुज्ञः इवातितृष्णः अत्र सर्वत्र सवर्णदीर्घसन्धिः सत्वत्सलः जष्ट्वं सद्वत्सलः वत्सः पुनः उत्तमम् शुभ्रं यशः अत्र अनुस्वारसन्धिः यशो मूर्तम् अत्रापि उत्तमम् अस्ति अग्रे व्याकरणांशः सः दकारान्त पुल्लिङ्ग तत्शब्दः प्रथमा एकवचनं सः दिलीपः नन्दिनी स्तन्यम् अकारान्त नपुंसक अत्र क्षीरस्य विषये अस्ति किल अकारान्त नपुंसकलिङ्ग नन्दिनी स्तन्यशब्दः द्वितीया एकवचनं वा स्तन्यं द्वितीया एकवचनं क्षीरम् अनिन्दितात्मा एकक्षणम् अत्र स्तन्यम् इत्युक्ते स्तने भवं यत् एतदपि तद्धितम् अस्ति स्तने भवं यत् दट् विच रिसैड्स् इन् द ब्रेस्ट अथवा क्षीरम् समासः अपि अग्रे अग्रे समासं कुर्मः अनिन्दितात्मा नकारान्त नपुंसकलिङ्ग अनिन्दितात्मन् शब्द प्रथमा एकवचनम् अर्थः कः अनिन्दितात्मा अनिन्दितात्मा इत्युक्ते यस्य दोषः यस्मिन् दोषः नास्ति दोषः इति न अनिन्दित यस्य कमपि यस्मिन् किमपि निन्दा नास्ति गर्हणं न करोति पश्यामः अगर्हितस्वभावः गर्हणम् इत्युक्ते निन्दा निन्दा यस्मिन् निन्दा नास्ति यस्मिन् निन्दा नास्ति सत्यम् सद्वत्सलः निन्दा क्षम्यतां निन्दा इति तेलुगु भाषायां निन्दास्तुति अपि अस्ति प्रायः अन्यासु भाषासु अपि अस्ति
यदि भगवन्तं पूजयामः श्लोकरूपेण अथवा गीतरूपेण केवलं सर्वदा भवान् एवमस्ति तादृशमस्ति इति गुणान् एव न वदन्ति। यदा कदा निन्दामपि कुर्वन्ति। आम् अन्यासु भाषासु अपि अस्ति वा? आम् आम् महोदय, संस्कृते अपि अस्ति। संस्कृते अपि अस्ति। रोस्टिङ्ग् इति अस्तु, निन्दास्तुति। निन्दास्तुति। वत्सहुत न सद्वत्सलः अकारान्त पुल्लिङ्ग सद्वत्सल शब्दः प्रथमा एकवचनं। वत्सलः सत्वत्सलः यस्मिन् वत्सलः इत्युक्ते प्रेमं यः प्रदर्शयति अथवा यस्मिन् स्नेहभावम् अस्ति, वात्सल्यम् अस्ति। सत् अत्र सत् इत्युक्ते सज्जनः, सत्पुरुषः एवं। मधुमती महोदय, प्रश्नः अस्ति वा? प्रश्नः नास्ति महोदय. This Ninda Stuti, there is one famous thing in Tamil. So I just thought it's a very interesting thing where this Ramana Maharishi says that, he says, who's more intelligent or who's more smart. I give you something, you give me something. I give you, nothing that is worth, which is my mind and things like that. But you give me Sorga or you give me moksha. So you are a very bad businessman, is what he says. अस्तु, धन्यवादः. सत् इत्युक्ते अत्र साधुः, सज्जनः. अत्र प्रशस्तः विद्वान् इति केवलं पर्यायपदमस्ति, परन्तु अस्मिन् सन्दर्भे साधुः सज्जनः इति स्वीकर्तव्यम्. वत्सलः इत्युक्ते स्नेहयुक्तः, स्निग्धः, यस्मिन् स्नेहभावमस्ति, प्रेमभावमस्ति. अतः समस्तपदस्य अर्थः सज्जनेषु स्नेहयुक्तः अथवा सज्जनेषु प्रेमयुक्तः, दिलीपः. अत्र सर्वत्र दिलीपस्य किं वदामि, प्रशंसाम् एव दृश्यते, प्रशंसा एव दृश्यते किल. अनिन्दितात्मा अस्ति, सद्वत्सलः अस्ति, तदनन्तरं यशः यशः न अतितृष्णः, एतत् सर्वाणि विशेषणानि एव. अग्रे वत्सहुत अवशेषम्, अकारान्त पुल्लिङ्ग वत्सहुत अवशेष शब्दः द्वितीय एकवचनम्. अस्य पदस्य एकपदरूपेण एव अर्थं दातुं न शक्नुमः, वाक्यरूपेण एव अर्थं वक्तुं शक्नुमः. महोदय, पुल्लिङ्ग वा? इट्स् स्तन्यं विशेषणं, प्रायः नपुंसकलिङ्गः. अवशेष वत्सः च वाक्यरूपेण वदामि चेत् यज्ञे वत्से यज्ञाय वत्साय उपयोगानन्तरम् अवशिष्टं उत्तमं. परन्तु प्रथमं वत्साय इति वक्तव्यं. किमित्युक्ते प्रथमं मातुः क्षीरं वत्सः पिबति, तदनन्तरमेव यज्ञे उपयुज्यते. उत्तमम्. एवं सौम्यमहोदयया दीयते वत्सस्य पानानन्तरं होमविधौ उपयुज्य यत् शिष्टं तत् वत्सहुत अवशेषम्. नपुंसकलिङ्गं पदमस्ति. पपौ लिट्लकारम् इति मन्ये. आदातु लिट्लकार प्रथमपुरुष एकवचनम्.
अर्थः कः? एकक्षणं प्रशान्त महोदय। पीतवान् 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 अपिबत्। प्रशान्त महोदय वदतु। अत्र वत्सस्य पानान्तरं then like there it is used for the yagya, and what is left, this is what it means. सत्यं। प्रथमं नन्दिन्याः पुत्रः पिबति नन्दिन्याः क्षीरं, तदनन्तरं होमे उपयुज्यते। सो पहले बच्चा पीता है, उसके बाद जो कुछ बचता है वो यज्ञ में यूज करते हैं। उससे भी जो बचता है वह दिलीप दिलीपः पीता है। अवगतम्? धन्यवादः। आमां। वसिष्ठेन सुलभमेव। वसिष्ठेन अकारान्त पुल्लिङ्ग वसिष्ठशब्दः तृतीया एकवचनम्। अर्थः? वसिष्ठेन मुनये गुरुना प्रायः। कृता अभ्यनुज्ञः। कृत अभ्यनुज्ञः दत्त अनुमति। दत्त अनुमतिः। कृत अभ्यनुज्ञः अकारान्त पुल्लिङ्ग कृत अभ्यनुज्ञः अनुज्ञ शब्दः प्रथमा एकवचनं। कस्मिन् विषये अस्ति? कस्य विषये अस्ति? दिलीपः। विशेषणमस्ति दिलीपस्य। शुभ्रं अनुमति प्राप्तः, विहित अनुमतिः। अनुमति प्राप्तः। अनुमति प्राप्तः। नॉट दत्त अनुमति, प्राप्त अनुमति। No, that also you can we've done abhyasas, right? Depending on how you do the yasmai dattah saha, anumatihi yasmai dattah saha dilipah, yena dattah vasishtena dattah, that is also datta anumatihi, anumati dattah. But if we take it as Yasmai Dattaha, then it becomes Dileepaha. You remember we did something similar. Krita Yanujyaha Shubhram Akarantan Napumsakalinga Shubhra Shabdaha Shubhram नपुंसकलिंग द्वितीया एकवचनम्। शुभ्र शब्दं द्वितीया एकवचनम्। अर्थः? शुभ्रं श्वेतं। शुद्धं। यशः मूर्तम् इव अतिदृशि। यशः सकारान्त पुल्लिंग नपुंसकलिंग यशस् शब्दः मूर्तम् इव अतिदृशि। प्रथमा एकवचनं वा? यशः मूर्तम् इव। यशः मूर्तम् इव पपौ, अतः द्वितीया विभक्तिः। द्वितीया अस्ति। मूर्तम् इव यशः। अत्र यशः इति दिलीपस्य विशेषणं नास्ति। यशः मूर्तम् इव पपौ। मूर्तं यशः इव पपौ। अग्रे पश्यामः। मूर्तम् अकारान्त नपुंसकं वा? मूर्त शब्दः द्वितीया एकवचनम्। अर्थं न जानामि महोदय। मूर्तम् इत्युक्ते मूर्तम् इत्युक्ते रूपम्। सो अत्र यशः, कोऽपि यशः यशसः कोऽपि रूपं नास्ति किल? प्रेम इत्यस्य किमपि रूपं नास्ति। क्षीररूपेण क्षीरमूर्तं यशः पपौ। क्षीरमूर्तं यशः पपौ। सो
He drank Yashaha in the form of Nandini's milk. Iti asti. He drank Yashaha. He drank milk in the form of Yashaha. No? No, other way. Yasha doesn't have any rupam, kila. So, tasya khira rupena saha pitavan. So, this part I am also not 100% clear why Kalidasa says he drank Yasha. Mama api samyak na avagatam. So his children become very, I mean, his lineage becomes very famous. So it gives him yashas because of that. Oh, evam. It's like a Utpreksha Alankara. That's what it is called. Kaha alankaraha? Utpreksha Alankara. It's like a... expectation, no? No, not expectation. It is like, as if it is being, it's like a exaggeration. Oh. So it means he drinks milk in the form of Yashasa. What does it mean? As if his yashas has come in the form of milk. Parantu saha yashaha kimartham pibati? It gives him yashas. I mean, that milk gives him putra pautran, who are all, like Ajaha, Dasharatha, Ramaha, Sarve, they're great people. So that gave him Kriti. I don't know. I'm just making up. So, See, Kshiram panena saha yashaha agachati va? Yashah, he gets yashas. I mean, because he gets a putra, and then, he Tatvara gets... yashaha agachati va? Yeah. I'm न जानामि महोदय. I'm just... न भवती यदुक्तं प्रायः सत्यमेव. अत्र क्षीरं यशसः मूर्तम् अस्ति वा? No, his yashas, which is, which he derives because of his putra pautraha, is due to this milk. परन्तु अत्र मूर्तम् अस्ति, एम्बाडिमेण्ट् इत्यर्थः आङ्ग्लभाषया. महोदय, क्षीरं पीत्वा यशस् प्राप्नोति. So why the word murtam is there? See, that is the alankara, utpreksha alankara. See, Ramaha Vigravan Dharma, there is a Dharmo Vigravan Rama. Vigravan Ramaha iti, that is, see, like Dharmasya... Embodiment of Dharma. Dharmasya Rupam iti Valmikihi Uktavan iti. Avagatam. Yashasya Rupam Dugdham. अत्र कस्य मूर्तं किम् अस्ति? यशस्य रूपं दुग्धम् इति अवगन्तुं शक्नोमि. यशसः रूपं दुग्धम्. यशसः रूपं दुग्धं सः पीतवान् वा? That's why I was confused. That part I was not very, very clear. कमपि पृष्ट्वा अग्रे वक्तुं प्रयत्नं करोमि. अतितृष्णः. मूर्तम् इव अतितृष्णः. अकारान्त पुल्लिङ्ग अतितृष्ण शब्दः. यशः मूर्तम् इव
अतितृष्णशब्दः प्रथमा एकवचनं वा? प्रथमा एकवचनं दिलीपस्य विशेषणमस्ति। अत्र अत्यन्तं पिपासितः अथवा उत्सुकः अस्ति। सन्तानाय उत्सुकः सः। महोदय, एकः प्रश्नः। अस्मिन् श्लोकात् पूर्वं श्लोकाः सन्ति वा? आमामाम्। ओके, ते अपि दिलीपस्य सद्गुणं वदन्ति एव इत्यहं मन्ये। Instead of drinking the milk in the forest, सः वदति, not now, प्रथमं वत्सः नन्दिन्याः वत्सः पिबति, तदनन्तरं यज्ञाय उपयुज्यते, तदनन्तरम् एव अहं पिबामि इति he must have told Nandini, right? I mean, that also he knows the dharma. सत्यं सत्यं, प्रायः he knows, definitely he would have acted that way. नन्दिनी स्तन्यम्। नन्दिन्याः स्तन्यं, नन्दिनी स्तन्यम्। कीदृशः समासः? षष्ठी तत्पुरुष। अनिन्दितात्मा। तं नन्दिन्याः स्तन्यं तं। तद् इति not तं, is it तत्? तत्तेतानि तत्तेतानि। तत् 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 तत्। धन्यवादः। अनिन्दित आत्मा, अनिन्दित, न निन्दित अनिन्दित, न निन्दित अनिन्दित, नै तत्पुरुष। न निन्दित वा निन्दितः वा? न निन्दितः अनिन्दितः, नै तत्पुरुष। देन् अनिन्दितः आत्मा यस्य सः अनिन्दितात्मा। उत्तमं। तत् सः कीदृशः समासः? बहुव्रीहि अनिन्दितः आत्मा, षष्ट्यर्थ समानाधिकरण बहु। उत्तमं। सत्वत्सलः, सज्जनेषु वत्सलः प्रदर्शयति, वात्सल्यं प्रदर्शयति। कीदृशं समासः? सत्वत्सलः सज्जनेषु। सप्तमी तत्पुरुष। सप्तमी सज्जनेषु। विग्रहं किं भवति महोदय? सज्जनेषु वात्सल्यः। न सत् एव तस्य सप्तमी रूपं, बहुवचनं। सत् शब्दस्य सप्तमी बहुवचनरूपं किमस्ति? सति, सतोः, सत्सु। सत्सु। सत्सु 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 वत्सलः एव। वत्सलः इत्युक्ते यः वात्सल्यं प्रदर्शयति सः वत्सलः। सत्सु वत्सलः सत्वत्सलः। सप्तमी तत्पुरुषः। So वत्सल इति पदस्य समासं न क्रियते तत्र, न करणीयम्। वत्सलः प्रायः समासः नास्ति, तत्र विग्रहं भवेत्। पश्यामः। वत्स and लच्, वात्सल्यम् अस्य। लच् प्रत्यय, कीदृशः प्रत्ययः महोदय? लच् इति पश्यामः, न जानामि। वत्से
कामः अस्ति अस्य अस्ति इति वत्सलः पुत्रादि स्नेहपात्रे This उत्तमं पदमस्ति every प्रतिपदम् अर्थपूर्णः पूर्णमेव and आम् कालिदासः अस्ति किल Pratipadam, it's so beautiful, but it must have existed for Kalidasa to use. Vatsala is not a Nutana Padam, He Kalidasa is invented using. a lot of padas also. But Vatsala must have existed because प्रायः प्रथमश्लोके अपि वयं दृष्टवन्तः किल प्रजानाम् अधिपः किमर्थं तत्र प्रजा इति उपयुक्तवान् कालिदासः किमित्युक्ते सः सन्तानम् इच्छति very very pregnant with meaning as they say in English. महोदय सत् तत्र तत् तकारान्तशब्दं वा सत्सु वत्सलः इत्युक्ते सत् इत्ये तस्य सन्तौ सन्तः तत् शब्दं वा सत् शत्रुरूपम् अस् प्लस शत्रु सत्यम् So Sati Saptami Ati Abhi, oh no, but the meaning is different. एतत् दृष्टवन्तः अग्रे वत्स उत अवशेषम् वत्सः च हुतः च वा वत्स हुतः इतरेतरद्वन्द्वः अस्ति चेत् वत्सः च हुतः च किं भवति वत्स हुतः नपुंसकलिङ्गं पदं वत्स हुतं हुते वनं वने वनानि वत्सः च हुतं च वत्स हुते इतरेतरद्वन्द्वः तदनन्तरं वत्स हुत हुतानन्तरम् अवशेषं वत्स हुते अवशेषं वा द्विवचनमस्ति एकवचनं स्वीकरोतु वत्स अवशेषम् एव अस्ति चेत् कथं वक्तुं शक्नुमः वत्सस्य अवशेषं परन्तु अत्र द्विवचनमस्ति कथं वत्सहुतयोः अवशेषः तम् परन्तु महोदय what will it be like in English if you say it won't Sashti? How will it be Sashti? I'm not. Vatsa hute means hutayoho. The leftover of the child and yajna. एवम् आङ्ग्लभाषाया न चिन्तितव्यम् आम् महोदय बहु क्लिष्टमस्ति तस्य आङ्ग्लभाषया अनुवादमपि न कर्तुं शक्नुमः कृताभ्यनुज्ञः कृता अभ्यनुज्ञा यस्य सः यस्य अभ्यनुज्ञा कृता सः सत्यम् अति कृष्णः अतितृष्णः प्रादिसमासः वा अतितृष्णः कथं प्रादि अति
उपसर्ग अस्ति वा? अति उपसर्गं नास्ति। नास्ति। अति तृष्णा न जानामि महोदय। अति तृष्णः इत्युक्ते किं समासः भवति? मम प्रथमचिन्तनम् आसीत् अतितृष्णः यस्य सः बहुव्रीहि इति अहं चिन्तितवान्, परन्तु पुस्तके कोविदपुस्तके एवं दीयते, अतिशयिता तृष्णा यस्य सः। अतिशयिता इत्युक्ते ग्रेट् कथं अस्तु महोदय, अतिशयिता vast. His thirst was very huge, vast eva. Intense. Intense. Astu, jhatiti prashnan pruchhatu. It should be easy by now. Papau. Kaha papau. Saha papau. Drishah saha. अनिन्दितात्मा सः पुनः कीदृशः सः सद्वत्सलः सः पुनः कीदृशः सः कृताव्यनुज्ञः सः ओके पुनः कीदृशः सः अतितृष्णः सः एतदपि विशेषमेव। पुनः कीदृशः कृत अभ्यनुज्ञः केन अभ्यनुज्ञः वसिष्ठेन अभ्यनुज्ञः किम् अभ्यनुज्ञः नन्दिनी स्तन्यं न किं पपौ नन्दिनी स्तन्यं पपौ किं ड्राङ्क् किं पीतवान् नन्दिनी स्तन्यं पीतवान् किं पपौ नन्दिनी स्तन्यं पीतवान् कीदृशं नन्दिनी स्तन्यं वत्सहुत अवशेषं नन्दिनी स्तन्यं पुनः कीदृशं शुभ्रं पुनः कीदृशं यशः इव मूर्तं नन्दिनी स्तन्यं तावदेव मूर्तं यशः इव इति दीयते। यथा मया उक्तम् एतत् मया अपि सम्यक् न अवगतम्। अहं किञ्चित् चोदनं कृत्वा पृष्ट्वा ज्येष्ठारं पृष्ट्वा प्रयत्नं करोमि। क्षम्यतां महोदय, there's a kankan doshah, द्वितीया in the table vatsa hota va is धन्यवादः। अत्र पुस्तके एवं दीयते, सौम्यमहोदयया अपि एवमेव दीयते, किम् इव पपौ मूर्तं यशः इव पपौ। मया सम्यक् न अवगतम्। Anybody understand this? पूर्वमेव चर्चां कृतवन्तः अस्तु अस्तु, अहं पृष्ट्वा वक्ष्यामि अनन्तरम्। अन्वयं करोतु। सः अनिन्दितात्मा सत्वत्सलः वसिष्ठेन कृताभ्यनुज्ञः नन्दिनी स्तन्यं शुभ्रं मूर्तम् इव यशः अतितृष्णः मूर्तम् इव यशः पपौ।
सत्यम्। अनिन्दितात्मा सत्वत्सलः अतितृष्णः वसिष्ठेन कृताभ्यनुज्ञः सः वत्सहुत अवशेषं नन्दिनीस्तन्यं शुभ्रं मूर्तं यशः इव पपौ। तावदेव। प्रश्नाः सन्देहाः सन्ति वा? Just a comment, Mahodaya, or maybe my sandeh. So, krita thapratya, krita abhyanugyaha, takpratya karmani prayoge api upayujyate, kartari prayoge api upayujyate. एवं वा? How we do the Vigraha Vakya, right? See, Krita, see, Nandini Vishaye or Vasishtasya Vishaye api vayam upayojitum shaknumaha. See, Kritaha Abhyanugyaha येन कृतः सह। अनुज्ञा येन सह इत्युक्ते वसिष्ठः वसिष्ठः कृतः सो तत्र कर्मणि कर्तरि see Vasishtha did that so he and then karmani prayoge is a krita anugyah is dilipah vasishtena krita anugyah प्रायं वक्तुं शक्नुमः। सत्यम्। So again, सम्बन्धात् एव वयं ज्ञातुं शक्नुमः। सन्दर्भेन आमां सत्यं। सो एवं रीत्या वयम् अभ्यासान् अपि कृतवन्तः किल। गृहिणी दानं करोति, भिक्षुकाय दानं करोति, दत्तधनः इति दत्तधनः। उदाहरणं सत्यम्। अस्तु। रघुवंशस्य सर्वान् श्लोकान् कोविदपुस्तके यानि सन्ति यान् सन्ति सर्वान् वयम् अन्वयरचनां कुर्मः। यदा वयम् आरम्भं कृतवन्तः तस्मिन् समये किञ्चित् कठिनं भासते सर्वम्। इदानीं किञ्चित् सुलभम् इति मन्ये। भवान् calm or what do you think? Are better? मम मनसि किञ्चित् धैर्यम् आगच्छति। मम मनसि कालिदासस्य श्लोकम् अहं कथं पठितुं शक्नोमि, कालिदासः कः, अहं कः इति मम मनसि अभवत्। इदानीं कालिदासेन निर्मितं रचितं काव्यं आनन्दं ददाति, भयं न, आनन्दं ददाति। मम बहु सुन्दरं सुन्दरं मम मनसि अस्ति प्रायः वयम् अलङ्काराणां विषये अपि इतः पूर्वमेव यदि वयं कृतवन्तः चेत् काव्यस्य सौन्दर्यमपि द्रष्टुं शक्नुमः। चिन्ता नास्ति। अहं रामनारायण महोदयं पृष्टवान्, यदा यदा भवान् रघुवंशस्य श्लोकेषु अलङ्कारान् पश्यति तत् कक्षायां पाठयतु इति सः पाठयिष्यति। That way also we can enjoy. उत्तमरीत्या सः पाठयति महोदय। आमां सत्यम्। रघुवंशस्य श्लोकेषु प्रश्नाः सन्देहाः सन्ति वा? सर्वेषां मनसि कथम् अस्ति कालिदासस्य श्लोकानां विषये? इदानीं कथम् अस्ति? पूर्वं कथम् आसीत्? यदा भवान्
कक्षे वदति तदा सुलभमेव इति मन्ये, परन्तु यदा पुस्तकं पुस्तके दृष्टामि चेत् बहु कठिनम् अस्ति। मल्लिना क्षम्यतां, वदतु वदतु। स्मरणं कष्टमस्ति महोदय। आम्, सत्यम्। अतः एव मल्लिनाथस्य व्याख्यानं समीपं स्थापयित्वा एव कालिदासस्य श्लोकान् अवगन्तुं शक्नुमः। भवान् मल्लिनाथस्य व्याख्यानम् अपि पठितवान् वा? न न न। अहं मल्लिनाथस्य व्याख्यान अवगमनार्थं टिप्पणी पठितवती वा? No, I need you to explain that. तस्य विषये टिप्पणीः सन्ति। Oh. Somebody else has written tippani to explain Mallinatha Vyakhyana, which explains Kalidasa's works. जीवन पर्यन्तं आजीवनं सुधा महोदय, कथमस्ति भवत्याः विषये? And the very interesting, Mahodaya. The play of words. It's fantastic. सत्यम्. माधवी पुष्पस्य fragrance इति just from a distance, it's just so beautiful. मम मनसि दुःखम् अस्ति, अहम् एतत् केवलं श्लोकानाम् अर्थमेव बोधयितुं मम शक्तिः अस्ति, तस्य सौन्दर्यम् अहं प्रदर्शयितुं न शक्नोमि, क्षम्यतां। मम अपि भाषायाः उपरि नैपुण्यं नास्ति, केवलम् अर्थमेव वक्तुं शक्नोमि. We need some talented teacher to explain the beauty. Mahodaya, you did a fantastic job, Mahodaya. No, I'm saying in general, these are not like reading some prose, right? See why he used praja, prajanam adhipaha, all those things. If some experienced teacher teaches us, we'll know the intricacies of why Kalidasa used certain words. Same way when we studied Bhagavad Gita, why Krishna calls Arjuna as Partha in one place and some other names in some other place, it's not random. So that's what I meant. अस्मिन् स्तरे वयं दिसेव सत्यम् अवगन्तुं शक्नुमः महोदय. परिचयरूपेण अस्ति, सत्यम्. Near the ocean, we are just standing at the sand. प्रशान्त महोदय, कथम् अस्ति कालिदासस्य श्लोकाः? They are good. Like I enjoyed it. But then one thing what I see is I have to work a lot. I'm doing it. Yes, I will go. शनैः करोतु. Yeah, but thank you very much for letting me continue, and I'm working on it and enjoying also. धन्यवादः. अस्तु, समापयामः वा अत्र? So Mahodaya, will this be your last class? I mean, will you be doing something else? न, छन्दः अस्ति, अलङ्काराः सन्ति, तदनन्तरं वाङ्मयपरिचयः अपि विषयमस्ति. So we'll continue till probably December. Hopefully we'll need January for revision. Subhashitani. I gave all 20 Subhashitas as homework. You will not do in class? एकवारं गृहकार्यं पश्यतु, you will understand. अस्तु सुधा महोदय, मङ्गलश्लोकं करोतु, तदनन्तरं चर्चां कुर्मः. ॐ पूर्णमदः
पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः महोदय। धन्यवादः।